शिवलोकनीयम् नान्यत्रतोष्मप्यातिजनः सक्षु पीत्वा पया शुष्करदुग्धसिन्धु सारं जलं जलमिदेरैकस्तं कैक्षिर् केशान्तिराकृष्णि परमाणुभिस्तं निर्मापतस्तोहने किललामभूत् तावन्ते विकलते प्रणभापतिज्ञं यत्तेषमनुमकं नहि रूपमस्ति भक्तं कुते सुनरोगनिहारी निःशेष निर्विजगत्तयोपमानम् बिम्बं कलङ्कमलनं कुनिशाकरस्य यद्वासरे भवतु पाण्डुपलासकल्पम् कल्पान्तकालमृताचलिता चलेन किं मन्द्रादिशिखरं चलितं कदाचित् निर्धूमवर्तिरपवर्तित तैलपूरा कृष्णं जगत्रमिदं प्रकटीकरोषि गम्यो न जातमृतं चलिता चलानां दीपोपरस्मतिनाथगत प्रकाश नास्तं कदाचिदुपियासि न राहुगम्य स्पष्टीकरोषयुगपज्जगन्ति नम्भोधरोधरनरुद्रमहाप्रभावा सूर्यातिशाय महिमासु मुनीन्द्रलोके नित्योदयं दलति मोहिमहन्धकारं गम्यं न राहुवदनस्य न बाधिजानम् भवसन्ततिसन्निबद्धं पापं क्षणाक्षयम् पैति शरीरभाज्याम् आक्रान्तलोकमलिनीलमशेषमासु सूर्यांशविमसलमन्धकारम् मत्वेति नाथ तव संस्तवनं मयेदमारभ्यते तन्द्रियावितवप्रभावात् चेतो हरिश्रतस्तान्नलिनीदलेषु मुक्ताफलद्युतमुपैतनो दिविन्दु आस्तां तवस्तवनमस्त समस्तदोषं तुसंहितापि जगतां दुरितानि भक्तामरप्रणतिमूलमुनिप्रभाणामुद्यूतकन्दलितपाकितमुदितानं सम्यक्तृणं विनिपादयुगं युगादा बालं बलं भवदरीपतितां जनानां श्रोतुं समुद्यतिमतर्वितत्रपोहं बालं देहाय जलसंस्थितिं मन्यते शिविना शेषाद्भिः।